श्रीमीनाक्षीपञ्चरत्नम् उद्यद्पानुसहस्रकोटिसदृशां केयूरहरोज्ज्वलां बिम्बोस्नीं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं मुक्ताहाररसत्किरीटरुचिरां पूर्णेन्दुवक्त्रप्रभां चिञ्जिन्नु पुरकिङ्किणि मणिधरां पद्मप्रभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं श्रीविद्यां शिव वामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीमत्सभानायकी श्रीमच्छकविघ्नराजजननीं प्रणतोस्मि मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारामिदीं श्रीमत्सुन्दरनायकीं बयहरां ज्ञानप्रदां निर्मलाम् क्षामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणा वेणुमृदङ्गवाद्यरसिकां नानाविदाडम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारामिधि नानायोगिमुनीं ग्रहृन्निवसतीं नानार्थसिद्धिप्रदां नानापुष्पविराजितां रियुगलां नारायणेनचितां ना नादब्रह्ममयीं परात्परतरां नानार्ततत्त्वात्मिकाम् ಮೀನಾಕ್ಷೀಂ ಪ್ರಣತಸ್ಮಿ ಸಂತತಮಹಂ ಕಾರುಣ್ಯವಾರ ನಿಧಿ ಮೀನಾಕ್ಷಿ ಪಂಚರತ್ನ ಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ಈ ಶ್ಲೋಕ ನಿಮಗೆಲ್ಲ ಇಷ್ಟ ಆದರೆ ಲೈಕ್ ಮಾಡಿ ಮತ್ತೆ ಈ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡೋದನ್ನ ಮರಿಬೇಡಿ ಎಲ್ಲರೂ ಖಂಡಿತವಾಗೂ ಶೇರ್ ಮಾಡಿ ಧನ್ಯವಾದ